श्री गुरुभ्यो नमः। हरि ओम। ऐ भो प्रियाः संस्कृतछात्राः, अद्य परिप्रश्नेन भाषाध्ययनम् इत्याख्यायां मालिकायां वाच्यानाम् अथवा प्रयोगानां विषये वयं जानीमः। कर्तृवाच्यं, कर्मवाच्यं, भाववाच्यम् अथवा कर्तरि प्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगश्चेति यानि वाक्यानां विधानि सन्ति तानि अनुसृत्य अहं प्रश्नान् पृच्छामि। यतः नित्यजीवने एतादृशानि वाक्यानि वयम् उपयुज्य सम्भाषणं कुर्मः। यावदावश्यकं तावत् वयं जानीमः। तद्विषये कांश्चन प्रश्नान् प्रष्टुम् इच्छामि। यथा पूर्वं सिद्धाः भवता पत्रेण, पुस्तकेन वा सह उपविश्य उत्तराणि लेखितुं प्रयत्नं कुरुत। अन्ते युष्माभिः प्राप्तान् अङ्कान् अधिकृत्य सन्देशं प्रेषयत। कुतो विलम्बः? शुभमस्तु। प्रथमः प्रश्नः अत्र विद्यते। प्रयोगाः कतिविधाः सन्ति? प्रयोगाः अथवा वाच्यानि कतिविधानि भवन्ति? अ चतुर्विधाः, इ द्विविधाः, उ त्रिविधाः, ऋ षड्विधाः। एतेषु विकल्पेषु किं भवेत् साधु उत्तरम् इति विचिन्त्य स्वीय पुस्तके लिखत। अस्तु, चिन्तितम् उत्तरम् इति भावयित्वा दर्शयामि। साधु उत्तरम् उ त्रिविधाः भवन्ति प्रयोगाः। यथा पूर्वं मया उक्तं, कर्तरि कर्मणि भावे चेति। कर्तरि प्रयोगे कर्तृपदं कस्यां विभक्तौ भवेत् इति मम द्वितीयः प्रश्नः। अत्र सन्ति चत्वारः विकल्पाः। अ प्रथमा, इ द्वितीया, उ तृतीया, ऋ चतुर्थी। कर्तृवाच्य वाक्येषु कर्तृपदं कस्यां विभक्तौ भवेत्? कर्तरि प्रयोगे कर्तृपदं कस्यां विभक्तौ भवेत् इति उत्तरं सिद्धम् इति भावयामि, दर्शयामि। साधु उत्तरम् अत्र विद्यते अविकल्पे प्रथमा कर्तरि प्रयोगे अथवा कर्तृवाच्य विशिष्टवाक्ये कर्तृपदं प्रथमा विभक्तौ भवेत्। तृतीयः प्रश्नः अत्र कर्मणि प्रयोगे कर्मपदं कस्यां विभक्तौ भवेत्? कर्मणि प्रयोगे कर्मपदं कस्यां विभक्तौ भवेत्? अ द्वितीया, इ प्रथमा, उ तृतीया, ऋ षष्ठी। कर्मवाच्य विशिष्टवाक्ये कर्मपदं कस्यां विभक्तौ भवेत्? उत्तरं सिद्धम् इति भावयामि। अत्र विद्यते साधु उत्तरम् इ प्रथमा। कर्मपदं प्रथमा विभक्तौ भवति कर्मणि प्रयोगे। चतुर्थः प्रश्नः कर्तरि प्रयोगे कर्मपदं कस्यां विभक्तौ भवेत् इति प्रश्नः। कर्तृवाच्य विशिष्टवाक्ये कर्मपदं कस्यां विभक्तौ भवेत्? अत्र सन्ति चत्वारः विकल्पाः। अ तृतीया, इ चतुर्थी, उ प्रथमा, ऋ द्वितीया। एतेषु चतुर्षु साधु उत्तरं चिनुत। चिन्तनार्थं 20 क्षणात्मकः कालः दत्तः आसीत्, स च समाप्तः। इदानीम् उत्तरं पश्यामः। साधु उत्तरम् अत्र विद्यते ऋ द्वितीया। कर्तरि प्रयोगे कर्मपदं द्वितीयायां विभक्तौ भवेत्। अस्तु, पञ्चमः प्रश्नः कर्मणि प्रयोगे कर्तृपदं कस्यां विभक्तौ भवेत् इति प्रश्नः। कर्मवाच्य विशिष्टवाक्येषु कर्तृपदं कस्यां विभक्तौ भवेत् इति प्रश्नः। अ द्वितीया, इ तृतीया, उ प्रथमा, ऋ पञ्चमी। एतेषु किं भवेत् साधु उत्तरं? स्वयं विचिन्त्य उत्तरं लिखत। सिद्धाः भवत। इदानीं साधु उत्तरं पश्यत। एकम् अङ्कं प्राप्नुत। कर्मणि प्रयोगे कर्तृपदं तृतीया विभक्तौ भवेत् इति नियमः। अस्तु, षष्ठः प्रश्नः अत्र अयं युष्माकं पुरतः
भावे प्रयोगे कर्तृपदं डैश विभक्तौ भवेत् इति प्रश्नः। चिन्तनकालः आरब्धः, 20 क्षणात्मकः कालः। साहाय्यार्थं चत्वारः विकल्पाः आगताः। षष्ठी, इ प्रथमा, उ द्वितीया, ऋ तृतीया। अत्र किं भवेत्? साधूत्तरं समीचीनम् उत्तरम् इति विचिन्त्य लिखत। अस्तु, सर्वे यूयं लिखितवन्तः इति भावयामि। अत्र पश्यत, ऋ तृतीया विभक्तौ भवेत् कर्तृपदं भावे प्रयोगे अथवा भाववाच्ये कर्तृपदं तृतीयायां भवति। सप्तमः प्रश्नः, अत्र भावे प्रयोगे कर्मपदं डैश भवेत् इति अत्र रिक्तस्थाने किं पदं भवेत् इति भवन्तः चिन्तनं कुर्वन्तु। अ आत्मनेपदम्, इ द्वितीयायाम्, उ न ऋ द्विकर्मकं भावे प्रयोगे अथवा भाववाच्ये कर्मपदं डैश भवेत्। उत्तरं प्रायः प्राप्तम् इति अहं भावयामि। साधु उत्तरं दर्शयामि। उ न इति विकल्पः अत्र भवेत् रिक्तस्थाने। भावे प्रयोगे कर्मपदं न भवेत्, यतः भाववाच्यवाक्येषु कर्मपदं न भवति, क्रियापदं तु अकर्मकम् एव भवति। अतः कर्मपदं स्थापयितुं लेखितुं तत्र अवकाशः नास्ति। अधुना अष्टमः प्रश्नः, कर्तरि प्रयोगे क्रियापदं डैश अनुसरति इति बहु सुलभः प्रश्नः। पुनः कर्तरि प्रयोगे क्रियापदं डैश अनुसरति। अ कर्तृपदम्, इ कर्मपदम्, उ करणपदं, ऋ तिङन्तम्। कर्तरि प्रयोगे क्रियापदं डैश अनुसरति। यथाशीघ्रं साधूत्तरं चित्वा लिखत। सम्प्रति साधूत्तरं पश्यत। अधुना अहं दर्शयामि। अकर्तृपदम् इति साधूत्तरमस्ति। कर्तरि प्रयोगे अथवा कर्तृवाच्ये क्रियापदं कर्तृपदम् अनुसरति। अतएव कर्तृवाच्यम् अथवा कर्तरि प्रयोगः इति सार्थकं नाम। अस्तु, नवमः प्रश्नः अत्र युष्माकं पुरतः। कर्मणि प्रयोगे क्रियापदं डैश अनुसरति। अ अव्ययम्, इ न उ कर्तृपदं, ऋ कर्मपदं। कर्मणि वाच्ये अथवा कर्मणि प्रयोगे कर्मवाच्ये क्रियापदं डैश अनुसरति इति अयं प्रश्नः। अस्तु, चिन्तनकालः समाप्तः। इदानीम् उत्तरम् अत्र दर्शयामि। ऋ कर्मपदम् अनुसरति। अतएव कर्मवाच्यम् अथवा कर्मणि प्रयोगः इति सार्थकं नाम वयं दत्तवन्तः। दशमः प्रश्नः अत्र परस्मैपदी क्रियापदं केवलं डैश प्रयोगे एव भवति इति प्रश्नः। यदि क्रियापदस्य तिङन्तस्य उपयोगं कुर्मः वाच्येषु प्रयोगेषु, तदा परस्मैपदिनः क्रियावाचकशब्दाः केवलं कस्मिन् प्रयोगे एव भवन्ति इति भवन्तः जानन्ति इति भावयामि। साधूत्तरं चिनुत। अकर्मणि, इ कर्तरि, उभावे ऋ सर्व। अत्र साधूत्तरमस्ति इ कर्तरि प्रयोगे। केवलं कर्तरि प्रयोगे एव उपयुज्यते। कर्मणि भावे प्रयोगे यदि क्रियापदस्य उपयोगः भवति तिङन्तस्य, तदा केवलम् आत्मनेपदिनः क्रियावाचकशब्दाः तत्र भवन्ति। अस्तु, एकादशः प्रश्नः। त्वं मां नमसि अस्य वाक्यस्य प्रयोगपरिवर्तनम् अथवा वाच्यपरिवर्तनं कथं भवेत्? सम्यक् चिन्तयन्तु। त्वं मां नमसि, अत्र चत्वारः विकल्पाः सन्ति। अ त्वया अहं नम्यसे, इ त्वया अहं नम्यते, उ त्वया अहं नम्ये, ऋ त्वया मां नम्ये। किं भवेत्? साधूत्तरम्। एतस्य वाच्यपरिवर्तनं कथं भवेत्? अस्तु, उत्तरं प्राप्तम् इति भावयामि।
अत्र विद्यते साधु उत्तरं त्वया अहं नम्ये। यतः त्वं मां नमसि इत्यत्र त्वं कर्तृपदमस्ति, अत एव नमसि इति मध्यमपुरुष क्रियापदं प्रयुक्तं। यदा वाच्यपरिवर्तनं भवति तदा कर्मणि प्रयोगे अथवा कर्मवाच्ये क्रियापदं कर्मपदम् अनुसरति। त्वया अहं नम्ये, अहम् इति अस्मत्शब्दस्य प्रथमाविभक्तौ एकवचनरूपमस्ति। अहं नम्ये इति तत्रापि आत्मनेपदिनः उत्तमपुरुषस्य एकवचनरूपं नम्ये इति भवेत्। 12 प्रश्नः युष्माकं पुरतः। पुष्पाणि विकसन्ति अस्य वाक्यस्य परिवर्तनं प्रयोगपरिवर्तनम् अथवा वाच्यपरिवर्तनं कथम् इति मम प्रश्नः। अपुष्पैः विकस्यते, इ पुष्पैः विकस्यन्ते, उ पुष्पेण विकस्यते, ऋ पुष्पैः विकसन्ति। एवं 4 विकल्पाः। तेषु विकल्पेषु किम् उत्तरं साधु भवेत् इति चिन्तनं भवेत् युष्माकम्। अस्तु, भवन्तः सर्वे चिन्तितवन्तः इति भावयामि। उत्तरम् अत्र पश्यत। अ पुष्पैः विकस्यते। पुष्पाणि इति वंसि अथवा प्रथमा विभक्तिः बहुवचनरूपम्। विकसन्ति अपि प्रथमपुरुष बहुवचनरूपम्। एतस्य परिवर्तनेन भावे प्रयोग अथवा भाववाच्यं भवति पुष्पैः विकस्यते। पुष्पैः इति त्रिसि अथवा तृतीयाविभक्तिः बहुवचनं भवति, किन्तु अत्र भावे प्रयोगः इति कारणत्वात् क्रियापदं कर्तृपदं न अनुसरति, कर्मपदम् अनुसर्तुम् अत्र विकसति इति अकर्मकक्रियापदमस्ति। अतः पुष्पैः विकस्यते इत्येव साधुरूपम्। अत्र विद्यते 13 प्रश्नः युष्माकं पुरतः। शिष्यैः गुरुः डैश। अत्र किं पदं भवेत्? शिष्यैः गुरुः कर्मवाच्यम् अस्ति। अ वन्द्यन्ते, इ वन्द्यते, उ वन्दन्ते, ऋ वन्दते। शिष्यैः गुरुः डैश। किं भवेत् अत्र उत्तरम् इति पश्यामः। अत्र विद्यते साधु उत्तरम् इ वन्द्यते। शिष्यैः इति कर्तृपदे बहुवचनरूपमस्ति, किन्तु कर्मपदे एकवचनरूपम्। अत्र कर्मणि वाच्ये अथवा कर्मवाच्यं कर्मणि प्रयोगः अस्ति, अतः वन्द्यते इत्येव साधुः भवति। गुरुः वन्द्यते, एकवचने एव गुरुः कर्मपदं, वन्द्यते एकवचनमेव। 14 प्रश्नः अत्र। डैश त्वं वन्द्यसे, डैश त्वं वन्द्यसे। अत्र 4 विकल्पेषु किं पदं भवेत् रिक्तस्थाने इति चिन्तयता। अ त्वाम्, इ अहम्, उ मया, ऋ मां। डैश त्वं वन्द्यसे। समयः अतीतः, चिन्तनकालः अभवत्। इदानीम् अत्र पश्यामः साधु उत्तरम् उ मया। मया त्वं वन्द्यसे इति कर्मवाच्यम् अस्ति अत्र, अतः कर्तृपदं तृतीया विभक्तौ एव भवेत्। अत्र अस्मत्शब्दस्य तृतीयारूपमस्ति मया इति, तदेव साधु भवेत्। 15 प्रश्नः अयं युष्माकं पुरतः। अहं वसामि इत्यस्य प्रयोगपरिवर्तनं कथं भवेत्? अहं वसामि इत्यस्य वाच्यपरिवर्तनम् अथवा प्रयोगपरिवर्तनं कथम्? अ मया उष्ये, इ मया वस्यते, उ अहम् उष्यते, ऋ मया उष्यते। एतेषु 4 वाक्येषु किं वाक्यं साधु भवेत् उत्तररूपेण इति विचिन्त्य लिखन्तु। अस्तु, समयः अभवत्। पश्यामः इदानीं साधु उत्तरम्। अत्र विद्यते ऋ विकल्पे मया उष्यते इति वाच्यपरिवर्तनं भवति अहं वसामि इत्यस्य। अहं वसामि अत्र कर्तृवाच्यं भवति, तस्य परिवर्तनं भाववाच्यं भवति अथवा भावे प्रयोगः भवति। किमर्थम् इत्युक्ते वसनिवासे इति धातुः अकर्मकधातुः अस्ति, तस्य परिवर्तनेन भावे प्रयोगः भवति। 16 प्रश्नः अयं युष्माकं पुरतः। गोपालः डैश रक्षति
अत्र रिक्तस्थाने किं पदं भवेत् इति चतुर्षु विकल्पेषु यानि पदानि दत्तानि सन्ति तानि अवलोक्य स्वयं विचिन्त्य उत्तरं पूरयता। अ गाः, इ गौः, उ गवा, ऋ गोः। किं भवेत् अत्र रिक्तस्थाने साधुपदम्? आम्, अ गाः, गोपालः गाः रक्षति, कर्तृवाच्यमस्ति, अतः कर्तृपदं प्रथमाविभक्तौ कर्मपदं द्वितीयाविभक्तौ च भवेत्। क्रियापदं च कर्तृपदम् अनुसरति, अतः गोपालः गाः, गौः गावौ गावः, गां गावौ गाः इति द्वितीयाविभक्तौ बहुवचने गाः इति रूपमस्ति, तदेव रूपं साधु भवति। 17 प्रश्नः युष्माकं पुरतः। डैश् कार्याणि क्रियन्ते, डैश् कार्याणि क्रियन्ते इत्यत्र रिक्तस्थाने किं पदं भवेत्? अ अहम्, इ अनेन, उ अयं, ऋ त्वम्। एतेषु चतुर्षु विकल्पेषु कः विकल्पः साधु उत्तररूपेण भवति? स्वयं विचिन्त्य लिखत। पश्यामः साधु उत्तरम् अत्र इ अनेन, अनेन कार्याणि क्रियन्ते। अहमिति न भवति, यतः उत्तमपुरुषक्रियापदं नास्ति। अयमपि न भवति, यतः कर्मणि प्रयोगविशिष्टं वाक्यमस्ति। त्वमपि न भवति, क्रियन्ते इति क्रियापदमस्ति। अतः इदं शब्दस्य पुंलिङ्गे अयम्, इमौ, इमे एतस्य तृतीयाविभक्तौ अनेन, नपुंसकलिङ्गेपि भवति, अनेन बालकेन कार्याणि क्रियन्ते इति प्रयोगं कुर्मः। अस्तु, 18 प्रश्नः अत्र युष्माकं पुरतः। युष्माभिः धाव्यते अस्य वाक्यस्य वाच्यपरिवर्तनम् अथवा प्रयोगपरिवर्तनं कथम्? वाक्यं युष्माभिः धाव्यते। अ यूयं धावथ, इ यूयं धावन्ति, उ यूयं धावामः, ऋ यूयं धाव्यते। चिन्तनकालः अभवत्। इदानीं पश्यामः साधूत्तरं किमिति। अत्र विद्यते साधूत्तरम् अ यूयं धावथ। युष्माभिः इति युष्मत् शब्दस्य तृतीया विभक्तिः बहुवचनरूपम् अस्ति। एवमेव तस्य प्रथमा विभक्तौ बहुवचने यूयम् इति भवति। यूयं, यदा यूयम् इति कर्तृत्वेन भवति तदा मध्यमपुरुष बहुवचनरूपं भवेत्, यूयं धावथ। अतः तदेव वाक्यं साधु भवति। 19 प्रश्नः अत्र आगतः। अस्माभिः यूयं किम् इति प्रश्नः। अत्र रिक्तस्थाने किं भवेत्? अस्माभिः यूयं किम्? अ पृच्छथ, इ पृच्छध्वे, उ पृच्छामः, ऋ पृच्छ्यध्वे। एतेषु चतुर्षु विकल्पेषु किं पदम् अत्र रिक्तस्थाने भवेत्? चिन्तयत, उत्तरं लिखत, सिद्धाः भवत। इदानीं पश्यत। अत्र अस्ति साधूत्तरं ऋ विकल्पे पृच्छ्यध्वे। अत्र कर्मवाच्यम् अस्ति, अतः कर्तृपदं तृतीयाविभक्तौ अस्माभिः अस्ति, कर्मपदं यूयम् इत्यस्ति, अतः मध्यमपुरुष बहुवचनरूपम् उत्तररूपेण भवेत्। अत्र पृच्छ्यध्वे इत्येव, यतः कर्मवाच्यम् इति कारणात् यकारस्य श्रवणं भवति तत्र। अन्तिमः प्रश्नः अत्र 20तमः। कर्मपदानुसारं संस्कृते त्रिविधाः धातवः सन्ति, तेषु अयं प्रकारः नास्ति। कः प्रकारः नास्ति? नाम कर्मपदानुसारं संस्कृते त्रिविधाः भवन्ति धातवः, तेषु अयं प्रकारः नास्ति। कः प्रकारः एतेषु नास्ति इति साधूत्तरं चिनुत। 4 विकल्पाः एवं सन्ति। अ अकर्मकाः, इ द्विकर्मकाः, उ त्रिकर्मकाः, ऋ सकर्मकाः। अयं प्रकारः न भवति। सः कः प्रकारः? अस्तु, पश्यामः साधूत्तरम् उ त्रिकर्मकाः इति प्रकारः नास्ति। अकर्मकधातवः भवन्ति, सकर्मकधातवः भवन्ति, द्विकर्मकधातवः भवन्ति, किन्तु त्रिकर्मकधातवः इति प्रकारः नास्ति। अस्तु,
सामान्य नित्यप्रयोगे नित्यव्यवहारे वयं कानिचन वाक्यानि उपयुज्य अस्माकम् अभिप्रायं वदामः। तत्र वाच्यानि अपि वयम् उपयुज्य कर्तृवाच्यं कर्मवाच्यं भाववाच्यम् उपयुज्य अस्माकम् अभिप्रायं वयं प्रकटीकुर्मः। तस्मिन् अवसरे कथं वाक्यं शुद्धं वदामः इति विचारे मया केचन विचाराः अत्र प्रस्तुताः सन्ति। भवन्तः प्रयोगः इति मया निर्मितं प्रस्तुतीकरणम् अथवा वीडियो दृष्ट्वा इतोपि जानन्तु, संस्कृतेन सम्भाषणं कर्तुं प्रयत्नं कुर्वन्तु। संस्कृतं तु सुलभमस्ति, किन्तु श्रद्धां वहन्तु, प्रीतिं वहन्तु, आदरं वहन्तु, सर्वमपि सुलभं भवति। पुनः पुनः प्रयत्नं कुर्वन्तु। एतत् पर्यन्तं श्रुतवन्तः दृष्टवन्तः धन्यवादः। पुनः मिलामः। शुभमस्तु।